श्रीनारदं पुराणं सङ्कटनाशनं गणेशोत्रं शंकुणमः पाशुकज्वलचर्यानुहर्योम्मः तस्मात् तस्मा जायतं मह मधु चैवं च मधु चैवं च शकरायुधं मह यतायति नमो नमः तत्पुरुषायैति नमो नमः गणपति देवता पूजनं वोंच्योपचार पूजन पूर्वक मह परलयाम जज्न जत्न मंता ने प्रथमक महिम्यो नमो नम सचंद्रपूभ्यो नमो नमस्कारा नमस्कोक गंधद्वारं दुरादर्शन नितपुषाकल्य बिजनमिमी अल्लाहबुल तो नम येद्रेन उप्यु गंधद्वारँ दुरादर्श नितपुष्टा ऐश्वरीभूता उपवीता बंधुतनोहरी वस्त्र भाज समर्पय्त वस्त्र समर्पय यदनोपैत पम पवित्रेति प्रियतामो नम भगवान जनि मुक्ता भावकिलन यदुनोपैत पम पवित्रेति प्रियतामो नम ओं अभिल्ज गुलाल्ज चुवाचंदोमे वचह सिंदूरण सामुक्ताया एक पूजा परमेशंताये तन्नो गणपतिदेवताभ्यं नमो नमः भगिलाज्ञलवानुं गणेशगौर्याद्या हि देवतां प्रियताय इति नमो नमः परिवाहाज्ञेन्द पुचुखलवान् ॐ सोमोक्षदन्तकविलोकर्णः लम्बोदरश्च विक्रोविनायकं ध्रूम्रकेत्रो बालचन्द्रो गजाननं तद्वादशहितानि नामानि त्रीचन्दनपठेन्दरः विद्या आरम्भे विवाहेण प्रवेशे निद्रामुजाय सङ्क्रामठ शङ्कलाजाय शुक्लां ब्रं ब्रं देवं श्रुवर्णं चतुर्भुजं प्रशन्नवज्ये द्याय नित्यं सर्वविधनवसन्तये ॐ विघ्नेश्वराय वरदाय सुरप्रियाय लम्भोदराय सकलाय जगद्विताय नाकारनाय श्रुतियज्ञविभूषितायम् सुताय गणनाथ नमो नमस्ते भक्ताय क्षणपराय सर्वेराय सुरप्रिया वेदी लाभम हीत लक्ष्य लाभ गणपति देवताय गणपतिदेवताएभ्यो नमो नम चाय हरिओं मह जैन कृत